वासुदेव गुरुब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ नमः शिवाय। आपादानवस्त्रान्तभुवनं ब्रह्माण्डमाविस्फुरतु ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवातामृतैः हस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवागाञ्जमे ध्यायेदीक्षितसिद्धये ध्रुववरं विप्रो विषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहा भजितहिमरुजा भासमाना भुजङ्गैः कण्ठे कालार्कपद्मा कलितशिशिकलास्तण्डकोदण्डहस्ता रक्षा रुद्राक्षमाला सुललितवपुषत्साम्भवा मूर्तिभेदा रुद्रा श्रीरुद्रसूक्तप्रकटितविभवान् प्रयच्छन्तु सौख्यम्। ॐ नमः शिवाय। ॐ नमस्ते रुद्रमन्यवमुदोदैशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यात ईश शिवतमा शिवं बभूव ते धनुः शिवाशरव्याया रमतया नो रुद्रहृदया याते रुद्रशिवातनूरघोरा पापकाशिनी तया नस्तनुवादन्तमया गिरिजन्ताभिराकरीः यामिषुं गिरिजन्तहस्ते विवश्यस्तवे शिवां गिरिप्रदां गुरुमार्गिन्द्रीपुरुषं जगतु। नमः सहमानाय दिव्याधिनाव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमः निषङ्गिणविशुधिमते तस्कराणां पतये नमो नमः वज्रे नमो नमः कृपाविभ्यो दिघागुंसभ्यो मुष्णकां पतये नमो नमो अधिभ्यो नक्कञ्चरभ्यप्रकुण्ठानां पतये नमो नमः पुष्टेशने गिरिजराय कुरुञ्चानां पतये नमो नमः विष्णुभ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छभ्यो विष्णुभ्यश्च वो नमो नमः अद्यभ्यो विद्येभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वगतभ्यो जागृद्भ्यश्च वो नमो नमः तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रुगुंहतीभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमः राज्ञेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यक्षुल्लकेभ्यश्च वो नमो नमः रथेभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः शत्रुभ्यः संगृहीतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः कुञ्जिष्ठेभ्यो दिशादेभ्यश्च वो नमो नमः
ऋभ्यो नमकृत्यभ्यश्च वो नमो नमः मृगयुभ्यश्च वो नमो नमः स्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शशिकण्ठाय च नमः कपर्दिने च वित्तकेशाय च नमः सहस्राक्षाय च शकधर्मणे च नमो गिरिशाय च ऋषिविशाय च नमो मेरुष्टमाय ते सुपते च नमो हर्षाय च वामनाय च नमो बृहते च वल्पीयते च नमो रुद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः सर्वे च धीराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्ध्याय च वज्राय च नमः श्रोत्रस्याय च दीप्याय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रमुखाय च नमो दूताय च मिहिताय च नमो निषङ्गिणे च शुद्धिमते च नमः तीक्ष्णे च वेत्रायुधिने च नमः स्वायुधाय च सुहन्वने च नमः श्रुत्याय च बध्याय च नमः कर्काय च दीप्याय च नमः सूर्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वज्राय च भक्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च दप्याय च नमो वाच्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च इन्द्रश्च मे सरस्वती च इन्द्रश्च मे पुरुषा च इन्द्रश्च मे बृहस्पतिश्च इन्द्रश्च मे मित्रश्च इन्द्रश्च मे वरुणश्च इन्द्रश्च मे वस्ता च इन्द्रश्च मे धाता च इन्द्रश्च मे विष्णुश्च इन्द्रश्च मे विष्णु च इन्द्रश्च मे वरुणश्च इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथ्वी च इन्द्रश्च मे अन्तरिक्षं च इन्द्रश्च मे द्यौश्च इन्द्रश्च मे दिशश्च इन्द्रश्च मे मूर्धा च इन्द्रश्च मे प्रजापतिश्च इन्द्रश्च मे अविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशतिश्च मे त्रयस्त्रिंशतिश्च मे चतुष्षष्टिश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशतिश्च मे षट्त्रिंशतिश्च मे चत्वारिंशतिश्च मे चतुश्चत्वारिंशतिश्च मे अष्टाचत्वारिंशतिश्च मे द्वादश्च प्रसवश्चाविदश्च क्रतुश्च सुवश्च विष्णुश्चान्त्यायन्त्यान्तश्च भुवनश्च भुवनश्चाधिपतिश्च ॐ